विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये। स्वात्मानमे वाद्वयं यः साक्षात् कृते प्रबोध समये। स्वात्मानमे वाद्वयं तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजास्यान्तरिवान्कुरो जगदिदं प्राज्ञर्विकल्पं पुनर्माया कल्पित देशकालकलनावैचित्र्य चित्रीकृतं मायावीव विजृम्भयत्यपि महायोगीव यस्वेच्छया तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। यत्साक्षात्करणाद्भवेन पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। नानाछिद्र घटोदरस्थित महादीप प्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः सन्दते जानामीति तमेव भान्तमनुभात्येत समस्तं जगा तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुस्त्रीबालान्ध जडोपमास्त्वहमिति भ्रान्ता भृशं वादिनः मायाशक्ति विलासकल्पित महाव्यामोहसंहारिणे तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तपुमान् जाग्रत्स्पानमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्वा स्वनुवर्तमान मिहमित्यन्त स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धता शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदता। स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामिता तस्मै श्री गुरुमूर्तये नम। इदं श्रीदक्षिणामूर्तये। भूरं भांस्यनलो नीलोऽम्बरमहार्णाधो हिमां सुपुमा नित्या भाति चराचरात्मकमिदं यस्त्वैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तथार्थ मनन्नाद्यानाश्च संकीर्तनात् सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वता सिद्ध्येतत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्। वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशया। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। मौनव्याख्या प्रकटित परब्रह्मतत्त्वं युवानं वर्षिष्ठान्ते वसदृशि गणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलित चिन्मुद्रमानन्दरूपं स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। इति श्रीमच्छङ्कराचार्यविरचितं श्रीदक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमे वाद्वयं यः साक्षात् कृते प्रबोध समये स्वात्मानमे वाद्वयं तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजास्यान्तरिवान्कुरो जगदिदं प्राज्ञर्विकल्पं पुनर्माया कल्पित देशकालकलनावैचित्र्य चित्रीकृतं मायावीव विजृम्भयत्यपि महायोगीव यस्वेच्छया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति। वेदवचसा यो बोधयत्याश्रितान्। यत्साक्षात्करणाद्भवेन पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाछिद्र घटोदरस्थित महादीप प्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः सन्दते जानामीति तमेव भान्तमनुभात्येत समस्तं जगा तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुस्त्रीबालान्ध जडोपमास्त्वहमिति भ्रान्ता भृशं वादिनः। मायाशक्ति विलासकल्पित महाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तपुमान् जाग्रत्स्पानमिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्वा स्वनुवर्तमान मिहमित्यन्त स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धता शिष्याचार्यतया तथैव पितृपुत्राद्यात्मना भेदता। स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामिता तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरं भांस्यनलो नीलोऽम्बरमहार्णाधो हिमां सुपुमा नित्या भाति चराचरात्मकमिदं यस्त्वैव मूर्त्यष्टकं नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद् विभो तस्मै श्री गुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणा तथार्थ मनन्नाद्यानाश्च संकीर्तना। सर्वात्मत्व महाविभूतिसहितं स्यादीश्वरत्वं स्वता सिद्ध्येतत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्। वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःख। परिच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशया। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। मौनव्याख्या प्रकटित परब्रह्मतत्त्वं युवानं वर्षिष्ठान्ते वसदृशि गणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलित चिन्मुद्रमानन्दरूपं स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। इति श्रीमच्छङ्कराचार्यविरचितं श्रीदक्षिणामूर्तिस्तोत्रं सम्पूर्णम्।